श्रीमद् वाल्मीकिरामायणं सुन्दरकाण्डं त्रिंशः सर्गः। प्रत्यक्षदर्शनेनावगत सकलसीतावृत्त शिंशपास्त एव हनुमान् सीताया समाश्वासननिश्चित निश्वासनयोर् गुणदोषो विमृशन् समुचितसमये समाश्वासनमेव आवश्यं कार्यम् इति निश्चिनोति। हनुमानपि विक्रान्तः सर्वं शुश्राव तत्त्वतः सीताया स्त्रिजटाया च राक्षसीनां च तर्जितम् अवेक्षमाणस्तां देवीं देवतामिव नन्दने ततो बहुविधां चिन्तां चिन्तयामास वानरः यां कपीनां सहस्राणि सुबहून्ययुतानि च दिक्षु सर्वासु मार्गन्ते सेयमासादिता मया। तारेण तु सुयुक्तेन शत्रौ शक्तिमवेक्षता गूढेन चरता तावत् वेक्षितमिदं मया। राक्षसानां विशेषश्च पुरीं चेयं निरीक्षिता राक्षसी राक्षसाधिपतेरस्य प्रभावो रावणस्य च यथा तस्य प्रमेयस्य सर्वसत्त्वदयावतः समाश्वासयितुं भार्याम् पतिदर्शनकाङ्क्षिणीम् अहमाश्वासयाम् येनां पूर्णचन्द्रनिबाननाम् अदृष्टदुःखां दुःखस्य न्यह्यन्तमधिगच्छतीं यदि ह्यहं समीमे सतीमेनां शोकोपहत चेतसां चेतनाम् अनाश्वास्य गमिष्यामि दोपवद्वगमनं भवेत्। गते हि मयि तत्रेयं राजपुत्री यशस्विनी परित्राणमपश्यन्ति जानकी जीवितं त्यजेत् यथा च स महाबाहुः पूर्णचन्द्रनिबाननः समाश्वासयितुं न्यायः सीतादर्शनलालसः निशाचरीणां प्रत्यक्षम् अक्षमं चाभिभाषितं कथं नु खलु कर्तव्याम् इदं कृच्छ्रगतो ह्यहम् अनेन रात्रिशेपेण यदि नाश्वास्यते मया सर्वथा नास्ति सन्देहः परित्यक्ष्यति जीवितम्। रामस्तु यदि पृच्छेन्मां किं मां सीता ब्रवीन् ब्रवीत् वचः किमहं तं प्रतिब्रूयाम् असम्भाष्य सुमध्य मां सीता सन्देशरहितं मामितस् त्वरया गतं निर्दहेदपि काकुत्स्थः क्रोधतीव्रेण चक्षुषा यदि बोध्योजयिष्यामि भर्तारं रामकारणात् व्यर्थमागमनं तस्य ससैन्यस्य भविष्यति अन्तरं त्वहमासाद्य राक्षसीनामवस्थितः शनैराश्वासयाम्यद्य सन्तापबहुलामिमाम् अहं घ्यति अनुश्चैव वानरश्च विशेषतः वाचं चोदाहरिष्यामि मानुषीमिह संस्कृतां यदि वाचं प्रदास्यामि विजातिरिव संस्कृतां रावणं मन्यमाना मां सीता भीता भविष्यति भविष्यति वानरस्य विशेषेण कथं स्यादभिभाषणं अवश्यमेव वक्तव्यं मानुषं वाक्यमर्थवत् मया सान्त्वयितुं शक्या नान्यतेयमित्मनिन्दिता सेयमालोक्य मे रूपं जानकी भाषितं तथा रक्षोभिस्त्रासिता पूर्वं भूयस्त्रासम मुपैष्यति। ततो जातपरित्रास्ता शब्दं कुर्यान्मनस्विनी जानाना मां विशालाक्षी रावणं कामरूपिणं सीतया च कृते शब्दे सहसा राक्षसी गणः नानाप्रहरणो घोरः समेयादन्तकोपमः ततो मां सम्परिक्षिप्य सर्वतो विकृतानना।
वदे च ग्रहणे चैव कुर्युर्यत्नं महाबलाः तं मां शाकाः प्रशाकाश स्कन्दांश्चोतय शाकिनां दृष्ट्वा च परिगा दावन्तं भवेयुः परिशङ्किताः मम रूपं च सम्प्रेक्ष्य वने विचरतो महत् राक्षस्यो भयवित्रस्ता भवेयुर्विकृतस्वराः ततः कुर्युः समाह्वानं राक्षस्यो रक्षसामपि राक्षसेन्द्राणि राक्षसेन्द्रनि नियुक्तानां राक्षसेन्द्रनिवेशने ते शूलशरनिस्त्रं शविविदायु विदायुतं पाणयः आपतेयुर्विमर्देऽस्मिन् वेगेनोद्वेगकारणात् समृद्धस्तैस्तु परितो विदमे राक्षसंबलं शक्नुयां न तु सम्प्राप्तुं परम्पारं महोददेहे मां वा गृह्णीयुरावृत्य बहवः शीघ्रकारिणः स्यादियं चागृहीतार्ता मम च ग्रहणं भवेत् हिंसाभिरुचया हिंस्युरिमां वाजनकात्मजां विपन्नं स्यात् ततः कार्यं रामसुग्रीवयोरिदम् उद्देशे नष्टमार्गोऽस्मिन् राक्षसैः परिवारिते सागरेण परिक्षिप्ते गुप्ते वसति जानकी विशस्ते वा गृहीते वा रक्षोभिर्मयि संयुगे नाशं पश्यामि रामस्य सहायं कार्यसाधने विमृशंश्च न पश्यामि योहते मयि वानरः शतयोजनविस्तीर्णं लङ्घयेव महोदधिं कामं हन्तुं समर्थोऽस्मि सहस्राण्यपि रक्षसां न तु शक्ष्याम्यहं प्राप्तुं परम्पारं महोदधेः असत्यानि च युद्धानि संशयो मे न रोचते कश्च निःसंशयं कार्यं कुर्यात् प्राज्ञय संशयं ससंशयं एष दोषा महान् हि स्यान् मम सीताभिभाषणे प्राणस्त्यागश्च वैदेह्या भवेदनिभिभाषणे भूताश्चाता विरुध्यन्ति देशकाल विरोधिताः विक्लवं दूतमासाद्य तमसूर्योदये यथा अर्थानर्थान्तरे बुद्धिर्निश्चितापि न शोभते घातयन्ति हि कार्याणि दूता पण्डितमानिनः न विनश्येत् कथं कार्यं वैक्लव्यं न कथं मम लङ्घनं च समुद्रस्य कथं नु न वृता भवेत् कथं नु खलु वाक्यं मे शृणुयान् नेद्विजे विजेत च इति सञ्चिन्त्य हनुमान् शकारमतिमान् मतिं रामम् क्लिष्टकर्माणं सुबन्धुमनुकीर्तयन् नैनामुजे नैनामुद्वेजयिष्यामि तद्बन्धुगतचेतनाम् इक्ष्वाकूनां वरिष्ठस्य रामस्य विदितात्मनः शुभानि धर्मयुक्तानि वचनानि समर्पयन् श्रावयिष्यामि सर्वाणि मधुरां प्रभुवन्गिरं श्रद्धास्यामि यथा सीता तथा सर्वं समाददे इति स बहुविधं महाप्रभावे जगदिपते प्रमदा मवेक्षमाणः मधुरं मति मधुरम् अमि अमिव अमित मधुरमविततं जगातवाक्यं द्रुमविटपान्तरमास्थितो हनुमान् इत्याश्रये श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे त्रिंशः सर्गः।